आदिमन्दिरं चतुर्विंशतितीर्थङ्करं देवम् आद्यमवासु जम्बूद्वीपक्षेत्रे आर्यखण्डे भारते शैव सम्बुद्धनगरे सुलपुराग्रामे प्रथम श्रावणमासे शुक्लपक्षे सप्तमी वीरदेवासंवत्सरे त्रिपुष्कर श्रीं क्लीं ऐं अर्हं वं मं हं सं तं पं वं वं मं मं हं हं सं सं तं तं पं पं झं झं झ्वीं झ्वीं क्ष्वीं क्ष्वीं द्रां द्रां द्रीं द्रीं द्रावय द्रावय नमो हते भगवते श्रीमते ॐ ह्रीं क्रों मं पापं खण्डय खण्डय जहि जहि दह दह पच पच पाचय पाचय ॐ नमो अर्हं झं झ्वीं क्ष्वीं हं सं झं वं राम आरोग्यार्थं वाराणसीवासिना सपरिवारस्य श्रेष्ठी श्रीमान पेरी अन्नन जी के आरोग्यार्थं अच्युत परिवारस्य कल्याणी श्रीलंका निवासिना सपरिवारस्य श्रेष्ठी श्रीमान रमेश चंद ताऊ मृत्यु विवर्तन वाले के आरोग्यार्थं खेड़ी निवासिना सपरिवारस्य श्रेष्ठी श्रीमान शुभम जैन जी सपरिवारस्य श्रेष्ठी श्रीमान आकाश जैन जी सपरिवारस्य श्रेष्ठी श्रीमती ममता दीदी जैन सपरिवारस्य श्रेष्ठी श्रीमान अभिषेक पार्श्व जैन जी सपरिवारस्य एवं संस्थान मैदानम की समस्त पशु पक्षियों के आरोग्यार्थम एवं समस्त देखने वाले सुनने वाले करने वाले सपरिवार एवं सकल दिगंबर जैन समाजस्य एवं प्राणी मात्रस्य सपरिवारस्य सर्वव्याधिं घिरन्तु व्याधिं घिरन्तु व्याधिं। बोलिए श्री शांतिनाथ भगवान की जय हो। शांति जिनेन्द्र करोतु शांतिं भगवत् जिनेन्द्र करोतु।